तस्य समागम्य दृष्टुमव्यागतो उपागम्या ब्रवि रामम् अगस्त्यो भगवान् ऋषं राम राम महाभाहो शृणु सनातनं येन सर्वानरिमस्ता समरे विगमिष्यति आदित्याहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे जय नित्यम् अक्ष अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यम् नमस्कृत पूजय स्वामी वस्वर भुवनेशरवात्कोश तेजस्वीरश्मी पवन एष देवासुरगना लोकाभस्तिष ब्रह्म महेन्द्रो धन लगा योमो यश्विम तो मनो वायुर्भ प्रजा प्राण करता